स्वाहा। ओम श्री कृष्णाय गोविंदाय गोविंदवल्लभाय बालगोपालाय नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। ओम श्री स्तुते लक्ष्मी शवत्ना हरात पार्श्वनगित्राणि रूपमस्मिन् व्यक्तमिष्टं शाणं वैशाणं सर्वलोकं वैशाणं महालक्ष्मी स्वाहा। ବର୍ତ୍ତମାନ ଘଟଣାଟା ହେଲା କାନଙ୍କର ମାଆଙ୍କର ଜାଗା, ଏ ପୀଠଟା ହେଉଛି ମାଆଙ୍କର। ପ୍ରଥମେ ମାଆକୁ ଦେବ। ओम उद्दिष्ट पुरुषे 320 भयमे सर्वस्थितः जस्यवसिवृद्धि भवति सानु। ओम उद्दिष्ट पुरुषे 320 भयमे सर्वस्थितः जस्यवसिवृद्धि भवति स्वामी स्वाहा। देवी ओम उद्दिष्ट पुरुषे 320 उद्दिष्ट पुरुषे 320 भयमे सर्वस्थितः जस्यवसिवृद्धि भवति स्वामी स्वाहा। देवी ओम उद्दिष्ट पुरुषे 320 भयमे सर्वस्थितः जस्यवसिवृद्धि भवति स्वामी स्वाहा। देवी ओम उत्तिष्ठ पुरुषे 320 भयमे सर्वस्थितः जस्यवसिवृद्धि भवति स्वामी स्वाहा। देवी ओम उत्तिष्ठ पुरुषे 320 भयमे सर्वस्थितः जस्यवसिवृद्धि भगवति स्वामी स्वाहा। देवी स्वस्ति पुण्याहं पुण्यां पुण्यां स्वस्ति विद्यापराय प्रजां शान्ति होतु कुत्रासि नागशस्त्र सुन्दरं बाबुधारवासं संनागवश सपरिवराय काणिमन्त्र होम दशमस्तुं चता प्रदातारवादं ग्रहणक्षेत्र एकादशस्थं भवमा भवतु शुभं भवतु चतुरामि जलमे जस्यमाया जस्मिन्नाम मंगलाय स्वाहा मंगलाय चंडिकाय स्वाहा चंडिकाय दुर्गाय स्वाहा दुर्गाय कालिकाय स्वाहा कालिकाय हिंगुलाय स्वाहा हिंगुलाय विरजाय स्वाहा विरजाय समलाय स्वाहा समलाय विमलाय स्वाहा।